वार्तावली मधुपायिनो दर्शकाः विनम्रम् अभिवादनम्। अहमस्मि सुनील जोशी, मया च सह वर्तते मम सहयोगिनी रेखा। अहमपि अभिवादये दर्शकान्। सुनील, प्रायशः वर्षद्वयपूर्वम् उत्थापितः वार्तावल्याः आद्यः पदक्षेपः सम्प्रति शतकपूर्तिं प्रति आसन्नोऽस्ति। अधुनावधिके च अस्मिन् क्रमे अस्माभिः दर्शकानाम् अपारः स्नेहो अधिगतः। सुभाषितानां माध्यमेन च वार्तावल्या भूरिशः बोधान् आत्मसात् कर्तुमपि प्रयत्तम्। रेखे, मधुरेयं त्वदीया गिरा। नूनं मधुरं प्रियं च सम्भाषणमेव लोकेभ्यः तुष्टिकरं सिद्ध्यति। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः, तस्मात् तदेव वक्तव्यं वचने का दरिद्रता। मीठी वाणी बोलने से सभी व्यक्ति प्रसन्न और संतुष्ट होते हैं, इसलिए सदैव मधुर वचन ही बोलने चाहिए। जब वाणी हमारे अधीन है और इसका कोई मूल्य भी नहीं देना पड़ता, तो फिर मीठे वचन बोलने में दरिद्रता कैसी? Always speak sweetly as it makes everyone happy. Why be afraid of using sweet words when speech is wholly under one's control and it does not cost anything extra? वचने का दरिद्रता कियती अर्थगंभीरा इयमुक्तिः। एवं चैव सार्थ सीमित शब्दैः सद्यस्तन घटनानां रुचिका प्रस्तुतिरेव अस्मदीय प्रवाहि वार्तानां वैशिष्ट्यभूता। कटु मधुर घटनाः अपि क्रमेऽस्मिन् सारल्येन प्रस्तोतुं प्रयतामहे वयम्। श्रीलंकायाः द्विदिवसीय यात्रावधौ कोलंबो मध्ये प्रधानमन्त्री नरेन्द्र मोदी अन्ताराष्ट्रिय वैशाख महोत्सवम् उद्घाटयत्। गंगारामया मन्दिरे पूजनं चाकरोत्। तथा चैव प्रधानमन्त्रिणा तत्र अन्ताराष्ट्रिय बौद्ध समारोहे सहभागेन सममेव डेकोयायां भारतीय साहाय्येन निर्मितस्य अत्याधुनिक सौविध्ययुतस्य रुग्णालयस्य लोकार्पणं, भारतवंशीय जनानां विशाल जनसभायाम् अभिभाषणं चापि विहितम्। जम्मू काश्मीरे पाकिस्तानस्य अपकृत्यम् अनारतं प्रवर्तते। नौशेरा क्षेत्रे पाकिस्तानद्वारा पुनः संघर्षविरामोल्लङ्घनकारणात् एका महिला मृत्युम् उपगता। केन्द्रीय गृहसचिवः राजीव महर्षिः राज्यपालेन मुख्यमन्त्रिणा च सह मिलित्वा राज्यस्य सुरक्षास्थितिं समैक्षत। अपरतः लेफ्टिनेण्ट् पदवर्तिनः उमर फैयाजस्य हत्याम् अनुसृत्य उपत्यकायाम् आक्रोशः वर्तते। त्रिवारं तलाक त्रयोच्चार प्रकरणे सर्वोच्च न्यायालये वादश्रवणं प्रवर्तते। इयं प्रथा मुस्लिमधर्मस्य अङ्गभूता न वा इति विषयः न्यायालयेन समीक्षिष्यते। केन्द्रेणोक्तं यदियं प्रथा लैङ्गिक समानता नारी प्रतिष्ठापकर्षिणी वर्तते। इतः पूर्वम् इलाहाबादोच्च न्यायालयेन प्रथेयम् असंविधानिकी ख्यापितासीत्। भारतीय इतिहासे प्रथमवारं कश्चित् सेवारतो न्यायाधीशः षाण्मासिक कारादण्डेन दण्डितः। सर्वोच्च न्यायालयस्य सप्तानां न्यायाधीशानां पीठेन कोलकातोच्च न्यायालयस्य न्यायाधीशः CS कर्णनः न्यायालयीयावमाननायै दोषी इति प्रमाणीकृत्य सद्यः एव तं निगड्य कारागारं प्रेषयितुम् आरक्षिमहानिदेशकः आदिष्टः। दिल्ल्याम् आम आदमी पार्टीति दले कलह अनुदिनं वर्धते। मुख्यमन्त्रिणा अरविन्द केजरीवालेन स्वीय मन्त्रिमण्डलात् कपिलमिश्रौ निष्कासितः, रूप्यकाणि स्वीकर्तुम् आरोपितः। कपिलमिश्रेण केजरीवालः सत्येन्द्र जैनात् 2 कोटि रूप्यकाणि स्वीकर्तुम् आरोपितः। तस्य च कुटुम्बीयाः नैकप्रवञ्चनेषु संलिप्ताः इत्यपि आक्षिप्तम्। पशुखाद्य प्रवञ्चन प्रकरणे बिहारस्य पूर्वमुख्यमन्त्रिणः लालू यादवस्य संलिप्तिमालक्ष्य समस्याः वर्धिताः। झारखण्डोच्च न्यायालयीयं निर्णयं परिवर्तयता सर्वोच्च न्यायालयेन आपराधिककापट्यविषये वादप्रवर्तनाय अनुमतं, सहैव 9 मासैः वादश्रवणम् उपसंहर्तुं च आदिष्टम्। पाकिस्तानद्वारा भारतीय नागरिकाय कुलभूषण जाधवाय श्रावितः मृत्युदण्डो अन्ताराष्ट्रिय न्यायालयेन अवरोधितः। भारतेन न्यायालयस्य असौ निर्णयः सत्कृतः। फ्रांसस्य राष्ट्रपतिनिर्वाचनेषु एमेनुएलः मैक्रोः विजयश्रियम् अध्यगच्छत्। मैक्रो वर्येण स्वीय प्रतिद्वन्द्विनी मरी लपेन् प्रतिशतं 65 मतानि विजित्य पराजिता। ऐतिहासिक विजयम् अमुमालक्ष्य विश्वस्य सर्वैः राष्ट्रैः मैक्रोः वर्धापितः। देशे अस्मिन् वर्षे तोषप्रद प्रावृषः सम्भावनाकारणेन सस्यानां कीर्तिमदुत्पादनं भविष्यति इत्याशास्यते। गोधूम तण्डुल द्विदल सहितानां खाद्यान्नानां 80,000,333 लक्षोत्तर 27 कोटि टनमितोत्पादनस्य ऊहा क्रियते। प्रिय दर्शकाः, अद्यतनो हि कालः अतिशय गतिशीलतामयो वर्तते।
सकलेषु च कालगतिक्रमे निबध्य व्यवहरत्सु सत्स्वपि निःशेषं जगत् सामाजिकसञ्चारमाध्यमानां कृपाश्रयम् अवलम्ब्य सर्वदा परस्परं सम्पृक्तमेव वर्तते। सुनील, कथ्यमिदम् उचितं, परन्तु अवधेयम् अति सर्वत्र वर्जयेत्। यन्त्रप्रधानेऽस्मिन् युगे स्मार्टफोन अर्थात् अत्याधुनिक चलदूरभाष यन्त्रं तु आबालवृद्धानां समेषामपि हस्तालङ्करणमेव विराजते। रेखे अस्य च उपयोगप्रसङ्गे प्रायशः लोकैः स्थानकालप्रयोगमर्यादा अपि उपेक्षते, विस्मर्यते वा। मन्ये कदाचित् तु व्यसनमिव परित्रासयति यन्त्रमेतत्। वृत्तिमेनामेव ख्यापयितुं प्रस्तूयते विशेषमेकं विवरणम्। जंगम दूरभाषयन्त्रम् अर्थात् मोबाइल ही आधुनिक समाजे मनोरञ्जनस्य उत्तमोपकरणत्वेन सम्पूज्यते। सञ्चारयुगीय युवानस्तु तत् आदिवसं धारयन्ते। एतच्च साम्प्रतं नित्यव्यवहारेण आमन्यते, यच्च प्रयोक्तारैः स्वेच्छयापि न त्यक्तुं शक्यते। वयं चलदूरभाषस्थान्तरजालपुटेन देशस्य देशान्तरस्य च अभिनववार्ताः सद्यः ज्ञातुं शक्नुमः। सामाजिक संचारेण दूरस्थमित्रेण स्वकुटुम्बेन सह तत्क्षणं संपर्कं साधयितुं तेषां च नूतन कुशलक्षेमं ज्ञातुं शक्नुमः। आज से 10-15 साल पहले तक हम सिर्फ यही हमें लगता था कि सिर्फ केमिकल एडिक्शन होते हैं, जैसे कि निकोटिन का, शराब का, इस चीज़ का। पर अभी कुछ सालों में एक फॉर्म ऑफ एडिक्शन जिसे हम कहते हैं इंटरनेट एडिक्शन या मोबाइल एडिक्शन, जिसे हम कहते हैं बिहेवियरल एडिक्शन, इसकी मात्रा काफ़ी ज़्यादा बढ़ने लगी है। अगर इस पे अभी ध्यान नहीं दिया गया तो ये एक बहुत विकराल रूप धारण कर सकती है। नूनं भवति सर्वसौविध्योपेतं यन्त्रमिदम् एतस्मात् कारणात् सर्वे सदैव तस्मिन् यन्त्रे एव व्यापृताः भवन्ति। तेन मनः सञ्चलायते। विद्यार्जन समये तु अस्य भृशं दुष्प्रभावः दृश्यते। विभिन्न मनोरञ्जकानुप्रयोगाणां माध्यमेन बालाः विद्यार्थिनश्च तत्रैव संलग्नाः भवन्ति। तेषाम् अध्ययने बाधा संजायते। अध्ययनं विहाय ते व्हाट्सएप, फेसबुक इत्यादिभिः अनुप्रयोगैः मित्रैः सह वार्तालापे रताः भवन्ति। चीज़ों के लिए तो ये बहुत ख़राब है। जैसे छोटे छोटे बच्चों को दे देते हैं तो वो उनके लिए बहुत हानिकारक है। उसकी जो रेडिएशन होती हैं वो जो दिमाग में जाती हैं वो नुकसान करती हैं। बच्चे को बहरा भी तक कर सकती हैं और हार्ट पर बहुत नुकसान करती हैं। तो इसलिए छोटे बच्चों को मोबाइल से दूर रखना चाहिए। बड़े बच्चों को भी मोबाइल उतना ही यूज़ करना चाहिए जितनी उनको आवश्यकता हो। साम्प्रतं प्रायः जनाः आसक्ताः सन्ति, यतः शरीरे अपि अस्य कुप्रभावः दृश्यते। यथा चलदूरभाषयन्त्रात् दृष्टौ मनसि हृदये च दोषोऽभिजायते। वर्तमान समये तदासक्तिमपाकर्तुं पितॄणां शिक्षकाणां च आवश्यकता वर्तते। ते च यदि छात्रान् पुत्रान् च चलदूरभाषदोषविषये शिक्षयन्ति तदा ईषत् साफल्यमवाप्तुं शक्यते। विषये अस्मिन् मनोचिकित्सकः सन्दिशति। सर्वसौविध्योपेतः भवति चलदूरभाषः, तल्लाभेन सह हानिरपि जायते। तस्य कीदृक् लाभः का हानिर्भवति इति अस्माकं वृत्तान्तस्य प्रयोजनमस्ति। तस्य उपयोगः कथं करणीयः इति अनेन वृत्तान्तेन परिज्ञानं भवेदिति आशास्महे। रूपित्रिकेण भीमेन सह अविनाश पाण्डेयः, डीडी न्यूज़। शिक्षणक्रमे तावत् विगतसप्ताहे अस्माभिः वर्णानाम् उच्चारणविषये अधीतमासीत्। अद्य च तमेव सूत्रम् अवलम्ब्य अग्रे सरामः वर्णानाम् उच्चारणस्थानानि अवगन्तुम्। नमस्कारः। अद्य पुनः संस्कृतशिक्षणक्रमे भवतीनां च हार्दं स्वागतम्। पूर्वतनकक्षायां वयं वर्णानाम् उच्चारणविषये पठितवन्तः। अद्य पुनः वर्णानाम् उच्चारणस्थानविषये पठिष्यामः। भवती अत्र आगच्छतु। एषः का काकः। एषः काकः। काकः किं करोति? काकः कुञ्जति। काकः कूजति। काकः कूजति। काकः वदति। किं वदति? काव् काव्। गच्छतु। भवान् अत्र आगच्छतु। एषः
कोकिलः कोकिलः कथं वदति? कुतः ध्वनि आयाति? कण्ठात्। तत्र प्राणायामः भवति। किं भवति? एकः भवति भस्त्रिका प्राणायामः, एकः भवति कपालभाति प्राणायामः। स्वरेण सह वदतु। सम्यक्। भस्त्रिकां करोतु। सम्यक्। कुतः ध्वनि आयाति? एवं हि यदा वयं विसर्गं वदामः तदा विसर्गं वदतु। ह ह ह काकः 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 गजः किं वदति? बालः बालः भवति। सिंहः सिंहः भवति न वा? तर्हि ध्वनि कुतः आयाति? कण्ठात्। गच्छतु। तो अकारस्य विसर्गस्य तत्र कवर्गस्य ध्वनि कुतः आयाति? कण्ठात्। किं स्थानं? कण्ठस्थानं भवति। अत्र आगच्छतु। एषा का? चटका। एषा चटका। एषा चटका किं करोति? ची ची करोति। चटका कुरुते ची ची ची। चटका कुरुते झिरका कुरुते झि झि। सम्यक्। ची ची। अत्र जिह्वा कुत्र गच्छति? तालुस्थाने गच्छति। ची ची ची। सम्यक्। इ वदतु। इ इ जिह्वा तत्रैव गच्छति। तत्र श भवति, य भवति, तालव्यस्थाने एव तत्र जिह्वा गच्छति। तो तत्र चकारस्य इकारस्य यकारस्य शकारस्य च स्थानं भवति तालव्यः। एते भवन्ति तालव्यवर्णाः। सम्यक्। तत्र एकः भवति उल्लूकः। कः भवति? तत्र उल्लूकः उ इति भवति। उ करोति ऊ ऊ। किं करोति? उ ऊ। किं करोति? उ करोति। तत्र उ इति स्वरः कस्मात् स्थानात् आगच्छति? ओष्ठात्। यदा वयं पानीयं वदामः, पानीयं पा पा वदन्ति न? पा। पुण्यं वदामः पा। तो तर्हि उकारस्य पकारस्य फकारस्य तत्र पवर्गस्य ओष्ठ्य स्थानं वर्तते। किं स्थानं वर्तते? ओष्ठस्थानं वर्तते। तत्र एषः अजगरः सर्पः वर्तते। सर्पस्य ध्वनिं जानन्ति न वा? अत्र आगच्छतु। करोतु। अस्य तत्र ध्वनि आयाति दन्तेभ्यः। जिह्वा तत्र लगति दन्ते। तु तर्हि सकारस्य स्थानं भवति दन्त। तत्र ताता थैया अपि वदन्ति। तु तर्हि एते वर्णाः कस्मात् स्थानात् आगच्छन्ति? तत्र दन्तस्थानात्। कस्मात् स्थानात् आगच्छन्ति? सम्यक्। तर्हि ऋकारस्य ऋषि वदामः। तो तर्हि एतेषां वर्णानां स्थानानि सन्ति मूर्धस्थानं वर्तते। भवद्भिः वर्णानाम् उच्चारणस्थानानि ज्ञातानि। साधु। साम्प्रतम् एकं गीतम्। अ क ख ग ग ग हेति कण्ठस्थानीया। अ क ख ग ग ग हेति कण्ठस्थानीया। इ च छ ज ज य शया तालुस्थानीया। री ट ठ ड ढ ण शरा मूर्धस्थानीया। ल त थ द ध न सेति दन्तस्थानीया। उ प फ ब भ म वर्णा ओष्ठस्थानीया। अनुनासिका गायन नमाश्च। अनुनासिका गायन नमाश्च। कंठतालव्या ए कंठोष्ट्य ओच। कंठतालव्या ए कंठोष्ट्य ओच। नासिकया ध्वन्यते नासिक्योनुस्वारः। विसर्गस्य कंठ दन्तोष्ठ वकारः। साधु। संपन्ना इयं कक्षा। आगामी सप्ताहे पुनः समागमिष्यामः।
तावत्पर्यन्तं नमस्कारः। दर्शकाः संस्कृतभाषा सन्दर्भे उक्तिरियं प्रसिद्धास्ति। एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुक् भवति। एनामेव उक्तिम् अनुसृत्य भवन्तः वार्तावली दर्शकाः गीतानुवाद स्पर्धायां समुचित शब्द संयोजनाय सर्वात्मना प्रयतन्ते। अद्य च पुनः सम्प्राप्ता अस्ति निर्णय घोषणा वेला। इति गीतस्य अनुवाद स्पर्धार्थं यथा पूर्वं प्रचुर संख्यायां प्रविष्टयः अधिगताः। आसु च अद्यतनो विजेता वर्तते मुम्बईतः राजेन्द्रः भावेः। वर्धापनानि विजेत्रीवर। वचनं देहि रे प्रिया, वचनं देहि रे प्रिया, त्वां विना न जीवे मां विना न जीवे भूत्वा पृथक्। वचनम् एतत् न वियोक्ष्यावः, वचनम् एतत् वचनं देहि रे प्रिया, त्वां विना न जीवे मां विना न जीवे भूत्वा पृथक्। वचनम् एतत् न वियोक्ष्यावः, वचनम् एतत् पथिकोऽहं मम ध्येयं त्वं वीचिरहं तीरं च हि त्वम् आयुषि एकत्र वसेव, आयुषि एकत्र वसेव। वचनं देहि प्रेयसि, त्वां विना न जीवे मां विना न जीवे भूत्वा पृथक्। वचनं न वियोक्ष्यावः, वचनं एतत् यदा मयाप्ता प्रीतिस्तव ममास्ति एव मियं याचा, प्रतिजन्म मिलेव हि एवं, प्रतिजन्म मिलेव हि एवम्। प्रणयः नौ स्यात् सदा युवा, सुख दुःखे मिलित्वा सहैव, सुख दुःखे मिलित्वा सहैव। वचनं देहि रे प्रिय, त्वां विना न जीवे वचनम् एतत् न वियोक्ष्यावः,
वचनम् एतत् वचनं देहि रे प्रिय त्वां विना न जीवेय मां विना न जीवेः भूत्वा पृथक् वचनम् एतत् न वियोक्ष्यावः वचनम् एतत्। मौलिकानुवादेन सहैव संगीतमाधुरी अपि मनमोहिनी अवर्तत। सुनील, अस्मदीयाः दर्शकाः आगामिने स्पर्धागीताय उत्कण्ठिताः लक्ष्यन्ते, तर्हि सूचयतु शीघ्रम्। भो प्रियदर्शकाः, इदमस्ति अभिनवं स्पर्धागीतम्। गीतस्य च अस्य मौलिकानुवादः भवद्भिः मई मासीय 22 दिनं यावत् प्रेषणीयः। स्पर्धा निर्णयः तदनु 27 दिनाङ्के घोषयिष्यते। वार्तावल्याः अद्यतनक्रमे सम्प्रति उपस्थितास्ति प्रियदर्शकानां पत्रचर्चावेला। वार्तावल्याः अधुनावधिके निःशेषमार्गक्रमणे सततं सङ्गच्छन् अस्मदीयः सम्मान्य दर्शकः सुनील कुमार माथुरः लिखति, वार्तावली शतक संप्राप्तिम् अभिलक्ष्य सकलोपि वार्तावली गणः कौतुकवचोभिः अभिनन्दनीयः। अशेषेपि अस्मिन् पदक्रमे वार्तावल्या दर्शकानाम् अभिरुचिम् औत्सुक्यं च सन्धारयितुं सर्वात्मना प्रयतितम् अस्ति। स्वीय लक्ष्याणि प्रति च पूर्णनिष्ठया समर्पणपूर्वकं वार्तावल्या 50 गीतानिपि संस्कृतेन साधितानि। अनुगृहीताः स्मः माथुर महोदय। वार्तावल्याः फेसबुक पटलेपि अस्मदीय दर्शकानां भूरिशः प्रतिक्रियाः अनारतम् अधिगम्यन्ते अस्माभिः। एवं च वयमपि प्रचुरम् उत्साहम् अनुभवामः। जितने भी मतलब संस्कृत प्रेमी हैं उस कार्यक्रम को बड़े प्रेम से देखते हैं। मेरा परिवार, मैं और मेरे छोटे बच्चे खास तौर से इस प्रोग्राम को हमेशा देखते हैं और संस्कृत सीखने वालों के लिए एक बहुत ही मील का पत्थर ये प्रोग्राम है। सम्प्रति च आसन्नाः वयम् अद्यतनाङ्कस्य अन्तिम चरणे। संस्कृत गौरवम् अनुभवद्भिः आयरलैंड देशीयैः जॉन स्कॉट्स विद्यालयीय छात्रैः सकल जगतो मांगल्यम् अभिकाङ्क्षितमस्ति मधुमधुरया वाण्या। आसेवन्तां भवन्तोऽपि। नमो नमः। May we